सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च च नमः शङ्गाय शङ्गाय नमश्च च नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नम उग्रायोग्राय नमश्च च नम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमश्च च नमो अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च चाग्रे वधाय च दूरे वधाय चाग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय च दूरे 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 वधाय च नमो नमश्च दूरे वधाय च नमः दूरे वधायेति दूरे वधाय च नमो नमश्च च नमो हन्त्रे नमश्च च नमो हन्त्रे नमो हन्त्रे नमो हन्त्रे च हन्त्रे नमो हन्त्रे च हन्त्रे च हनीयसे च हन्त्रे च हनीयसे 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 च नमो नमश्च हनीयसे च नमः च नमो नमश्च च नमो वृक्षेभ्यो नमश्च च नमो वृक्षेभ्यः नमो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो हरिकेशेभ्यो नमस्ताराय नमो हरिकेशेभ्यो नमस्ताराय हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय नमो नमस्ताराय नमः ताराय नमो नमस्ताराय नमः शम्भवे नमस्ताराय नमः शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे च मयो भवे च शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे च मयो भवे
मयो भवे च मयो भवे च मयो भवे च मयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शङ्कराय शङ्कराय नमश्च च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च च नमस्तीर्थ्याय तीर्थ्याय नमश्च च नमस्तीर्थ्याय नमस्तीर्थ्याय तीर्थ्याय नमो नमस्तीर्थ्याय च तीर्थ्याय नमो नमस्तीर्थ्याय च तीर्थ्याय च तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च तीर्थ्याय तीर्थ्याय च कूल्याय चकूल्याय कूल्याय च कूल्याय च कूल्याय च कूल्याय च कूल्याय च कूल्याय कूल्याय च नमो नमश्च कूल्याय कूल्याय च नमः च नमो नमश्च च नमः पार्याय पार्याय नमश्च च नमः पार्याय नमः पार्याय पार्याय नमो नमः पार्याय च पार्याय नमो नमः पार्याय च पार्याय च पार्याय पार्याय च पार्याय पार्याय च पार्याय पार्याय च पार्याय च पार्याय पार्याय च पार्याय च पार्याय च पार्याय च अवार्याय च पार्याय पार्याय च नमो नमश्च पार्याय पार्याय च नमः च नमो नमश्च च नमः प्रतरणाय प्रतरणाय नमश्च च नमः प्रतरणाय नमः प्रतरणाय प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय च प्रतरणाय प्रतरणाय चोत्तरणायोत्तरणाय च प्रतरणाय प्रतरणाय चोत्तरणाय प्रतरणायेति प्रातरणाय चोत्तरणायोत्तरणाय च चोत्तरणाय च चोत्तरणाय च चोत्तरणाय च उत्तरणाय च चोत्तरणायोत्तरणाय च नमो नमश्चोत्तरणायोत्तरणाय च नमः उत्तरणायेत्युत्तरणाय च नमो नमश्च च नम आलाद्याय लाद्याय नमश्च च नम आलाद्याय नम आलाद्याय लाद्याय नमो नम आलाद्याय च चालाद्याय नमो नम आलाद्याय च आलाद्याय च चालाद्याय लाद्याय च नमो नमश्चालाद्याय लाद्याय च नमः आलाद्यायेत्या आलाद्याय च नम आतार्याय तार्याय नमो नम आतार्याय च चातार्याय नमो नम आतार्याय च आतार्याय च चातार्याय तार्याय च लाद्याय लाद्याय च तार्याय तार्याय च लाद्याय आतार्यायेत्या आतार्याय चालाद्याय लाद्याय च चालाद्याय च चालाद्याय च चालाद्याय च आलाद्याय च चालाद्याय लाद्याय च नमो नमश्चालाद्याय लाद्याय च नमः आलाद्यायेत्या आलाद्याय च नमो नमश्च च नमः षष्ठ्याय षष्ठ्याय नमश्च च नमः षष्ठ्याय नमः षष्ठ्याय षष्ठ्याय नमो नमः षष्ठ्याय च षष्ठ्याय नमो नमः षष्ठ्याय च षष्ठ्याय च षष्ठ्याय षष्ठ्याय च फेन्याय फेन्याय च षष्ठ्याय षष्ठ्याय च फेन्याय च फेन्याय फेन्याय च फेन्याय च फेन्याय च फेन्याय च
फेन्याय च फेन्याय च नमो नमश्च फेन्याय च नमः च नमो नमश्च च नमस्सिकत्याय सिकत्याय नमश्च च नमस्सिकत्याय सिकत्याय नमो नमस्सिकत्याय च सिकत्याय नमो नमस्सिकत्याय च सिकत्याय च सिकत्याय च प्रवाह्याय च सिकत्याय च प्रवाह्याय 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 च प्रवाह्यायेति प्रवाह्याय चेति च ओम युञ्जानः प्रथमं युञ्जानो युञ्जानः प्रथमं मनो मनः प्रथमं युञ्जानो युञ्जानः प्रथमं मनः प्रथमं मनो मनः प्रथमं मनस्तत्पाय मनः प्रथमं मनस्तत्पाय मनो मनस्तत्पाय सविता तत्पाय मनो मनस्तत्पाय सविता तत्पाय सविता धियो धियः सविता तत्पाय सविता धियः सविता धियः धिय इति धियः अग्निं ज्योतिर्ज्योतिरग्निमग्निं ज्योतिर्निचाय्य ज्योतिरग्निमग्निं ज्योतिर्निचाय्य ज्योतिर्निचाय्य पृथिव्या निचाय्य ज्योतिर्निचाय्य पृथिव्याः निचाय्य पृथिव्या निचाय्य पृथिव्या अध्यधिपृथिव्या निचाय्य पृथिव्या अधि निचाय्येति निचाय्य पृथिव्या अध्यधिपृथिव्या अध्याधिपृथिव्या अध्याध्यध्या भरदाध्यध्या भरत आभरद अभरदित्यभरत्